आरात्ते गोग्नमुदमूर्षज्ञे चयत्वीरायुषं नमस्मेते अस्तु रक्षा च नो अवितदेव प्रोक्यता च शर्म यच्छद्युवरः स्तुहि श्रुतं गत्तसदयुवानं बृहन्नमेवमुपहत्वमुग्रं विराजयित्वे रुद्रस्तवानो अन्यन्ते अस्मन्निव बन्धु सेना परिणो रुद्रस्य हेतर्गुणक्तपरित्वे सख्यधर्मचरणायो अवस्थिरामगवद्भ्यस्तनश्वमेत्वस्तोकायतनयाय वृणया मीनश्चमशिवतमशिवोणः सुमना भव परमे वृक्षायुधन्निधाय कृत्यम्बसानाचरपिनाप्रदागहि विकिरितविलोहितनमस्ते अस्तु भगवः यास्ते सहस्रगुं हेतयोऽन्यमस्मन्निव बन्धुताः सहस्राणि सहस्रनामाहुवोस्तव हेतयः तासामीशानो भगवः पराचीनाम प्राकृतिः सहस्राणि सहस्रशो ये रुद्रा अभिभूम्याम् तेषागुं सहस्रयोजनेव धन्वानि तन्मसि अस्मिन् महत्यर्णवेन्दरिक्षे भवानि नीलग्रीवाश्रिगन्धाः सर्वाङ्गरक्षमाचराः नीलग्रीवाश्रिगन्धादवरुं रुद्रा उपस्थिताः ये वृक्षेषु सस्विद्यरा नीलग्रीवा विलोहिताः ये भूतानामधिपतयो विशिवासक्तवर्तिनः ये अन्येषु विविध्यन्ति पात्रेषु विगतो जनाः ये पतां प्रतिरक्षयैलहृदाय व्यदः ये एतानि प्रचरन्ति शुकावन्तो निषङ्गिणः ये एतावन्तस्य भूयागुंसस्य दिशो रुद्रावितस्मिने तेषागुं सहस्रयोजनेव धन्वानि तन्मसि नमो रुद्रेभ्यो ये पृथिव्याप्येऽन्तरिक्षे ये दिवि येषामन्नं वातो वर्षमिषमस्तेभ्यो दश प्राचीर्दश दक्षिणादशप्रतीचेर्दशोदीचेर्दशोद्वास्तेभ्यो नमस्ते नो वृणयन्तु जेयं विष्णो यस्य द्वेष्टितं भोजं भेदधामि त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव वन्दनान् मृत्योर्वंशीयमामृतात् यो रुद्रो अग्नव्यो अप्सु यमोषधीश यो रुद्रो विश्वाभुवनाविवेश तस्मै रुद्राय नमो अस्तु ॐ शान्ति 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 अग्निश्च म इन्द्रश्च मे सोम